शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विक्रमः। नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम्। ओम शांति शांति शांति। ओम नमो ब्रह्मादिभ्यो ब्रह्म विद्या संप्रदाय कर्तृभ्यो वंशऋषिभ्यो महद्भ्यो नमो गुरुभ्यः। सर्वोपप्लवरहितः प्रज्ञानघनः प्रत्यगर्थो ब्रह्मैवाहमस्मि ब्रह्मैवाहमस्मि। शङ्करं शङ्कराचार्यं केशवं वादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। ॐ नमो भगवते ॐ नमो भगवते वैवस्वताय मृत्यवे ब्रह्म विद्याचार्याय नचिकेतसे च। यह मंत्रः प्रचलति तस्य एकवारम् उच्चारणं कुर्मः। अशब्दमस्पर्शमरूपमव्ययम् अशब्दम् अस्पर्शम् अरूपमव्ययम् तथा रसं नित्यमगन्धवच्च यत् तथा रसं नित्यमगन्धवच्च यत् अनाद्यनन्तं महतः परं ध्रुवम् अनाद्यनन्तं महतः परं ध्रुवम् निचाय्य तन्मृत्युमुखात् प्रमुच्यते निचाय मृत्युमुखात् प्रमुच्यते। एकवारं भाष्यं पठति विवेक पठतु। अशब्दम् अस्पर्श एक क्षणम् अन्यः कोऽपि पठितुम् इच्छति वा? अहं वदामि। अशब्दमस्पर्शमरूपमव्ययम् तथा रसं नित्यमगन्धवच्च यत् एतत् व्याख्यानं ब्रह्माव्ययं यद्धि शब्दाभिमत्तद्व्यतीतं तु अशब्दाभिमत्वाद् अव्ययं न वेदी न क्षीयते अत एव नित्यम्। यद्धि वेदी तदनित्यमिदं तु न वेत्यतो नित्यम्। इदश्च नित्यम् अनाद्यविद्यमान आदिकारणम् अस्य तदिदमनादि। यद्ध्यादिमत्तत् कार्यत्वादनित्यं कारणे प्रलीयते यथा पृथिव्यादि। इदं तु सर्वकारणत्वादकार्यत्वात् नित्यं न तस्य कारणमस्ति अस्मिन् प्रलीयते।
तर्हि एतद् यदुक्तम् एतस्य व्ययः नास्ति, अतः एतत् तत्त्वम् आत्मतत्त्वम् अव्ययम् इति उच्यते। पुनः एतत् तथानन्तम् एतद् आत्मतत्त्वम् अनन्तम् अस्ति। एतस्य आत्मतत्त्वस्य अन्तं नास्ति। अन्तं नास्ति इत्युक्ते कार्यं नास्ति किमपि। तदग्रे भाष्यद्वारा दर्शयिष्यते। एतद् यदात्मतत्त्वमस्ति एतदात्मतत्त्वम् अशब्दम् इति कथनेन शब्द शब्दद्वारा न तु गृह्यते न च शब्दद्वारा एतत् उच्यते। अर्थात एतन्निमित्तमेव उच्यते अवाच्यम्। एतद् ब्रह्म अवाच्यमस्ति। अन्य पदान्तरेण अनिर्वाच्यम् इत्यपि वदन्ति। यद्यपि अनिर्वाच्यम् इति मायायाः कृते उपयुक्तमस्ति। अवाच्यम् अनिर्वाच्यम् अर्थात् यस्मिन् विषये इदमित्थम् इति वक्तुं न शक्यते तद् अनिर्वाच्यम्। अवाच्यम् अर्थात् यः वागादि इन्द्रियाणां विषयः एव न भवति। इन्द्रियादिभिः अथवा वागेन्द्रियद्वारा यस्मिन् विषये किमपि वक्तुं न शक्यते तदस्ति अवाच्यम्। एवम् अशब्दम् इति कथनेन अत्र श्रोत्रेन्द्रियद्वारा वागेन्द्रियद्वारा इन्द्रियद्वयस्य अपि कार्यमत्र न भवति इति तात्पर्यं सिद्धं भवति। एवं अस्पर्शं यदा उच्यते त्वगिन्द्रियद्वारा स्पर्श ज्ञानं भवति। अतः एतद् ब्रह्म त्वगिन्द्रियद्वारा स्पर्शद्वारा अवगम्यते वा इति स्पर्शेन्द्रियस्यापि विषयः नास्ति। अरूपम् इत्युक्ते चक्षुद्वारा अपि न गृह्यते इति कथनेन सर्वेषामपि इन्द्रियाणां विषयः न भवति इति एकम्। पूर्वम् उक्तमासीत् एतदात्मतत्त्वं सुसूक्ष्ममस्ति। सुसूक्ष्मम् इति दर्शयितुं पञ्चभूतानि उक्तानि सर्वाणि। सर्वं कार्यम् उक्तम्। सर्वाणि इन्द्रियाणि उक्तानि। सर्वे विषयाः उक्ताः। अनन्तरम् एकैकं कृत्वा कथं सर्वेपि विषयाः स्थूलाः इति भवन्ति। पुनः व्युत्क्रमेण यदि पश्यामः तर्हि सुसूक्ष्मता कथं प्राप्यते इत्युक्ते यस्मात् परमात्मनः मायाशक्तिद्वारा एतानि पञ्चतत्त्वानि उत्पन्नानि इत्युक्ते आकाशः। यस्मात् आकाशः उत्पन्नः। आकाशात् वायुः। वायोः अग्नि। अग्निद्वारा जलम्। जलतः पुनः पृथ्वी इति क्रमः अस्ति। एतेषां गुणाः अपि सन्ति। आकाशस्य शब्दः, वायोः स्पर्शः, पुनः आकाशद्वारा यदा वायुः उत्पद्यते तदा वायोः स्वस्य गुणः स्पर्शः अस्ति, परन्तु तस्मिन् शब्दः अपि अस्ति। आकाशस्य गुणः अपि प्राप्यते। पुनः वायोः अग्निः यदा उत्पद्यते तदा अग्नेः अपि गुणः अस्ति। अग्नेः गुणः अस्ति रूपम्। पुनः उपरिष्टात् अन्य गुणद्वयमपि अग्नौ
आगच्छति अर्थात अग्निः प्राप्नोति इत्युक्ते अग्नौ शब्दः अपि अस्ति स्पर्शः अपि अस्ति पुनः रूपमपि अस्ति एतेन क्रमेण यदा अग्निद्वारा अर्थात अग्नेः जलम् उत्पद्यते तदा जलस्य स्वस्य गुणः तेन सह अन्येऽपि त्रयः गुणाः एवं यदा पृथ्वी पृथिव्याः स्वस्य गुणः जलस्य गुणः रसः पृथिव्याः स्वस्य गुणः गन्धः पुनः अन्ये अपि गुणाः तत्र इत्युक्ते पृथिव्यां शब्द स्पर्श रूप रस गन्धाः एतावन्तः गुणाः भवन्ति एवं क्रमेण स्थूलता प्राप्यते पंचगुणाः इति किं सूचयन्ति स्थूलतां सूचयन्ति पृथिव्याः एवं पृथिव्याः एव सम्पूर्णं कार्यमस्ति ब्रह्माण्डं पृथ्वी एव इति इदानीम् एषा या पृथ्वी अस्ति एषा स्थूला इत्युक्ते सर्वेन्द्रियाणां विषयः अस्ति सर्वेन्द्रियाणां विषयः इत्युक्ते ज्ञानदृष्ट्या सर्वेषां ज्ञानेन्द्रियाणां विषयः अस्ति स्पर्शद्वारा अपि रूपद्वारा अपि इत्युक्ते चक्षुद्वारा अपि पृथ्वी ज्ञायते स्पर्शद्वारा अपि पृथ्वी ज्ञायते एवं सर्वेन्द्रियाणां कार्यं पृथिव्याः अवगमनं भवति ज्ञानं भवति सर्वेन्द्रियैः परं पृथ्वी कार्यमस्ति जलं तस्य कारणमस्ति यदि पृथिव्याः लयः इत्युक्ते कार्यं कारणे प्रलीयते पश्यतु यद्धि आदिमत् अर्थात यस्य उत्पत्तिः अस्ति प्रारंभः अस्ति तत्कार्यत्वात् तत् किमस्ति कार्यमस्ति भाष्यस्य पंक्ति अस्ति यद्धि आदिमत् तत् कार्यत्वात् अनित्यं कारणे प्रलीयते यथा पृथिव्यादि तत् स्वस्वकारणे प्रलीयते प्रलयं प्राप्नोति यथा पृथ्वी उत्पन्ना वायो जलादुत्पन्नः पृथ्वी अतः पृथ्वी अस्ति कार्यं पृथिव्याः कारणं किमस्ति जलम् पृथ्वी उत्पन्ना इति कारणात् पृथ्वी आदिमत् भवति अर्थात एतस्याः उत्पत्तिः अस्ति आदिः वर्तते एवं एषा पृथ्वी यदा लयं प्राप्नोति जले स्वकारणे यदा लयं प्राप्नोति तदा इदानीं केवलं चत्वारि एव तत्त्वानि तिष्ठन्ति आकाशः वायुः अग्निः जलम् जले एव सर्वमपि अत्र समाविष्टम् इत्युक्ते जले अदृश्यत्वेन पृथिव्याः गन्धादिकमपि सर्वं वर्तते यतोहि तत्कारणं कारणात् उत्पन्नम् एतत् यत् चर्च्यते स्थूल विषयस्य अर्थात पंचीकरणानन्तरम् एषा या स्थूल सृष्टिः अस्ति तस्य चर्चा अस्ति सूक्ष्मदृष्ट्या तु तत् सूक्ष्मं किमपि पृथ्वी अपि यथा जले पृथ्वी द्रष्टुं न शक्यते यतोहि सूक्ष्मतया अस्ति अतः सूक्ष्मभावः इति पृथक् स्थूलतया विचारं कुर्मः चेत् शीघ्रम् अवगम्यते सः एव नियमः सूक्ष्मे अपि वर्तते परं स्थूलतया विचारः क्रियते अतः जलम् अपि कार्यमस्ति इति चिन्तनीयम् यतोहि जलमपि आदिमत् अस्ति जलस्य उत्पत्तिः अस्ति अग्नेः अतः जलं यदा स्वकारणे विलीयते प्रलीयते इत्युक्ते अग्नौ प्रलीयते तदा
अग्नौ एव सर्वं समाविष्टमिति इत्युक्ते यत् किमपि अग्नितः परं दृश्यते स्म तत् सर्वम् इदानीम् अग्नौ एव समाविष्टं सूक्ष्मतया। एतत् यत् सूक्ष्मतया इदानीम् अस्माभिः दृश्यते तत् सर्वं महत्तत्त्वपर्यन्तं गच्छति। कथमिति क्रमेण पश्यन्तः स्मः। एवं अग्निः अपि आदिमत् अस्ति, आदिमान् अस्ति, एतस्य अपि उत्पत्तिः अस्ति। अतः अग्निः स्वकारणे यदा लयं प्राप्नोति, वायुः तस्य कारणं, वायौ यदा लयं प्राप्नोति तदा वायुः एव अर्थात् एतस्मात् इतः परम् अन्यददासीत् तत्सर्वं पुनः तस्मिन् लीनं। लीनम् इत्युक्ते तत्सर्वं तस्मिन् तत्सूक्ष्मत्वेन स्थितमिति भावः। वायुः अपि आदिमत् अस्ति, आदिमान् अस्ति, वायुः अपि उत्पत्तिः अस्ति, तस्य कारणम् अस्ति आकाशः। अतः वायुः अपि लयं प्राप्नोति। एवं आकाशः अपि आदिमत् अस्ति, आदिमान् अस्ति, तस्य अपि उत्पत्तिः अस्ति। आकाशः अपि लयं प्राप्नोति कस्मिन्? महत्तत्त्वे। महत्तत्त्वमिति माया प्रकृतिरेव, महत्तत्त्वे लयं प्राप्नोति। महत्तत्त्वम् इति माया इति परमात्मनः शक्ति अस्ति। माया कुत्र वर्तते? माया परमात्मनि अस्ति। शक्तिः, माया शक्तिः प्रकृतिः परमात्मनि वर्तते। अतः यथा पृथिव्याः अपेक्षया सूक्ष्मं जलम्, जलस्य अपेक्षया सूक्ष्मम् अग्निः, अग्नेः अपेक्षया सूक्ष्मं वायुः, तस्य अपेक्षया सूक्ष्मम् आकाशम्, तदपेक्षया सूक्ष्मं महत्तत्त्वम्। महत्तत्त्वमपि यस्य आश्रयेण तिष्ठति, यत्र वर्तते, तदपेक्षया अपि अर्थात तस्य आश्रयः महत्तत्त्वस्य अपेक्षया अपि सूक्ष्मम्। इदानीं वयम् अस्माकं नेत्राभ्यां परमात्मानं द्रष्टुं चिन्तयामः चेत् वयं वायोः परम् आकाशमपि सम्यक्तया द्रष्टुं न शक्नुमः, ग्रहीतुं न शक्नुमः। आकाशात् परं यत् महत्तत्त्वमस्ति तत् द्रष्टुं न शक्नुमः। ततोपि सूक्ष्मं परमात्मानं चक्षुद्वारा कथं द्रष्टुं शक्यते? अतः अहं चक्षुद्वारा परमात्मानं पश्यामि, ब्रह्म परमात्मानं पश्यामि इति दुराग्रहः कदापि न करणीयः। ईश्वरं चक्षुद्वारा द्रष्टुम् इच्छामि, एषः दुराग्रहः भवतु। अहं विष्णुं चक्षुद्वारा पश्यामि, विष्णुः मम चक्षुविषयः भवेत्। अहं शिवदर्शनं करोमि, चक्षुद्वारा पश्यामि इति आग्रहः भवतु। यदि एषः आग्रहः अस्ति तदर्थं तपः अस्ति। यथा भगवद्गीतायाम् उच्यते, मनः संपूर्णतया परमात्मनि स्थापितमस्ति, बुद्धिः परमात्मनि स्थिता अस्ति। बुद्धौ मनसि परमात्मानं विहाय अन्यः कोऽपि विषयः नास्ति। तेन न पिपासा अनुभूयते, न बुभुक्षा अनुभूयते। एकमात्र परमात्मानं एव पश्यन् तदेव ध्यायन्नस्ति। एवं स्थितिः अस्ति चेत् परमात्मा तस्य पुरतः भवति। तत्तद्रूपेण येन रूपेण यद् रूपेण वयं ध्यानं कुर्मः, चिन्तयामः। अतः सगुण परमात्मनः दर्शनमपि यदा भवति तदा स्मरणीयं सगुण परमात्मा
मायाम अधिकृत्य एव देह द्वारा दर्शनं ददाति। वास्तविकतया परमात्मा कः इति बोद्धव्यं चेत्, ज्ञातव्यं चेत्, तत्र परमात्मनः उपाधिः अपि अस्माभिः तस्मात् पृथक् करणीयः भवति। तदा एव तदेव मूलतत्त्वं, तदेव आत्मतत्त्वम्। उपनिषत् श्रुतिः तदेव बोधयति, तदेव बोधयन्ती अस्ति। अतः अत्र किमुक्तम्? इदं तु सर्वकारणत्वात् अकार्यम्। इदम् इत्युक्ते इदमात्मतत्त्वम्। सर्वकारणत्वात्, यतोहि मायातः आरभ्य सम्पूर्णं ब्रह्माण्डम् एतत्, एतेषां सर्वेषां मूलं कारणं किमस्ति? परमात्मा ब्रह्म चैतन्यमस्ति। अतः सर्वकारणम् एतदेव अस्ति ब्रह्म। सर्वकारणत्वात् इत्युक्ते परमात्मनः अन्यत् किमपि कारणं नास्ति। परमात्मा एव सर्वेषां कारणं, ब्रह्म सर्वेषां कारणं। परन्तु यथा पृथिव्याः कारणं जलं, जलस्य कारणम् अग्निः, तथा परमात्मनः अन्यत् किमपि कारणम् इति नास्ति। अतः सर्वकारणं परमात्मा अस्ति। सर्वकारणत्वात् परमात्मा स्वयं कार्यं नास्ति, अतः अकार्यम्। अकार्यत्वात् कार्यमस्ति चेत् जातस्य हि ध्रुवो मृत्युः, ध्रुवं जन्म मृतस्य च। यदि जातम् उत्पन्नम् अस्ति तर्हि तस्य नाशः अपि अस्ति। परमात्मा न तु तथा, ब्रह्म चैतन्यं न तथा उत्पन्नं न उत्पन्नम्। अतः ब्रह्म चैतन्यं कार्यं नास्ति। अकार्यत्वात् नित्यं, परमात्मा ब्रह्म चैतन्यं नित्यं, न तस्य कारणमस्ति यस्मिन् प्रलीयते। एतस्य परमात्मनः ब्रह्म चैतन्यस्य अन्यत् किमपि कारणं नास्ति चेत् परमात्मनः लयम् अन्यत्र कुत्रापि कथं संभवति? न भवति इति। एतावता अस्माभिः पूर्वं दृष्टमासीत्। तथा अनन्तम्। अनन्तम् इत्युक्ते अविद्यमानः अन्तः। अविद्यमानः अन्तः, अविद्यमानः, एतत् पठनीयमस्ति किल भाष्यम्? एकवारम् उच्चारयामः। तथा अनन्तम् यथानन्तम् अविद्यमानः अन्तः कार्यम् अस्य तत् अनन्तम्। अविद्यमानः अहन्तः कार्यम् अस्य तदनन्तम्। यथा कदल्यादेः फलादि यथा कदल्यादेः फलादि कार्योत्पादनेन कार्योत्पादनेन अपि अनित्यत्वं दृष्टम्। अपि अनित्यत्वं दृष्टम्। न च तथा न च तथा तथा अपि अन्तवत्वं ब्रह्मणः अपि अपि अन्तवत्वं अन्तवत्वं ब्रह्मणः ब्रह्मणः अतः अपि नित्यम्। अतः अपि नित्यम्। महतः महत्तत्वात् महतः महत्तत्वात् बुद्ध्याख्यात् परं विलक्षणम्। बुद्ध्याख्यातं नित्यविज्ञप्तिस्वरूपत्वात् सर्वसाक्षिः। नित्यविज्ञप्तिस्वरूपत्वात् सर्वसाक्षिः सर्वभूतात्मत्वात् ब्रह्म। सर्वभूतात्मत्वात् ब्रह्म। उक्तं हि एष सर्वेषु भूतेषु इत्यादि। उक्तं हि सर्वेषु भूतेषु इत्यादि। ध्रुवं च कूटस्थं नित्यम्। ध्रुवं च कूटस्थं नित्यम्। न पृथिव्यादिवत् आपेक्षिकं नित्यम्।
न पृथिव्यादिवत् अपेक्षितं नित्यत्वं नित्यत्वं तदेवं भूतं ब्रह्मात्मानं निचाय्य अवगम्य। तदेवं भूतं ब्रह्मात्मानं ब्रह्मात्मानं निचाय्य निचाय्य अवगम्य तम आत्मानं मृत्युमुखात् मृत्युगोचरात् तम् तम् आत्मानं मृत्युमुखात् आत्मानं मृत्युगोचरात् अविद्या काम कर्म लक्षणात् प्रमुच्यते वियुज्यते। विद्या कामकर्मलक्षणात् प्रमुच्यते विमुच्यते। तथा अनन्तम् अनन्तम् इत्युक्ते समास विग्रहं कृत्वा दर्शयति। अविद्यमानः अन्तः अन्तः इत्युक्ते कार्यम् अस्य इति तदन्तम् अविद्यमानः अन्तः अस्य इति अनन्तम् इति विग्रहः अस्ति। इत्युक्ते यस्य अन्तः न विद्यते अन्तः न विद्यते अन्तः इत्युक्ते किं कार्यम् यदि कार्यमस्ति चेत् तस्य अन्तः भवति। ब्रह्म परमात्मा कार्यं नास्ति अकार्यमस्ति अकार्यमस्ति एतस्मात् कारणात् ब्रह्म परमात्मनः अन्तः नास्ति अतः अनन्तम्। उदाहरणं दृष्टान्तं दर्शयति। वयं पश्यामः उदाहरणं यथा गंगाजी अस्ति गंगाजी प्रवहति। कदा आरभ्य गंगाजी अस्ति पश्यामः चेत् युगेभ्यः आवहोः कालात् गंगाजी अस्ति। परन्तु गंगायाः तदेव जलमस्ति वा इति तदेव जलं नास्ति। निरन्तरं जलं परिवर्त्यते। जलं जलमेव गंगाजी अस्ति जलमेव गंगाजी अस्ति। इदानीं जलं तदेव नास्ति। तथापि गंगाजी निरन्तरम् इति प्रवाहदृष्ट्या गंगाजी अस्ति इति उच्यते। एवं गंगायाः अत्र सापेक्षिकदृष्ट्या अन्यवस्तूनां सापेक्षिकदृष्ट्या गंगायाः नित्यत्वं वर्तते। यथा पृथ्वी अस्ति पृथ्वी कति युगेभ्यः अस्ति एवं पृथिव्याः नित्यत्वं वर्तते। परन्तु पृथ्वी अपि लयं प्राप्नोति पृथ्वी अपि लयं प्राप्नोति। तथैव एकं दृष्टान्तम् अत्र दर्शयति कदलीवृक्षस्य। कदल्यादेः यथा कदल्यादेः आदिपदेन अन्ये वृक्षाः यथा आम्रवृक्षः एकम् आम्रफलं वयं खादामः। आम्रफलं कुतः प्राप्तम् एकस्मात् आम्रवृक्षात् प्राप्तम्। सः आम्रवृक्षः कुतः एकस्मात् आम्रफलात्। तदाम्रफलं कुतः एकस्मात् आम्रवृक्षात्। सः वृक्षः कुतः एकस्मात् आम्रफलात्। अतः आम्रं नित्यम् अभवत् किल। कदली फलमस्ति कदली आदिपदेन आम्रादिकम्। यथा कदली कदल्यादेः अर्थात् कदल्याः फलादि कार्योत्पादनेन अपि अर्थात् एकः वृक्षः कदलीवृक्षः तस्मात् कदलीफलम् उत्पन्नं। तस्य कदलीवृक्षस्य कार्यं किं कदलीफलम् अभवत्। इदानीं तत् कदलीफलं नष्टं किल। सः वृक्षः अपि नष्टः किल।
परंतु तस्मिन्नेव वृक्षे अन्यः वृक्षः उत्पन्नः। अतः एकं कदलीवृक्षम् आरोपयति आजीवनं कदलीफलं प्राप्यते खलु। सः वृक्षः फलं दत्त्वा समाप्तः भवति, अन्यः वृक्षः तत्रैव तस्मिन्नेव स्थाने तस्मादेव भवति। एवं दृष्टान्तं दत्त्वा वदति यथा कदलीवृक्षादिकमस्ति अथवा आम्रवृक्षादिकं बीजद्वारा तेषां क्रमः, कस्यचित् मूलद्वारा क्रमः, एवं कदलीवृक्षस्य मूलं यदस्ति कार्यं भवतु परन्तु मूलं न समाप्यते, मूलादेव अन्यः कदलीवृक्षः इति क्रमेण प्राप्यते। तथा अर्थात कार्योत्पादनेन अपि कार्यस्य उत्पादनं करोति, तथापि अयं कदली वृक्षः एषः नष्टः न भवति। अर्थात तस्य अनित्यत्वं दृष्टं, तस्य वर्तमानता दृश्यते। एवं न च तथा अपि अन्तवत्वं ब्रह्मणः, एवं प्रकारेण अन्तवत्वं ब्रह्मणः अपि नास्ति। इत्युक्ते एतद् यद्यपि तद् कारणमस्ति, तस्य कार्यमस्ति, कार्यं नष्टं भवति, अन्ततो गत्वा कारणमपि नष्टं भवति, परन्तु ब्रह्मणः एवं नास्ति, न तथा। ब्रह्मणः अतः अपि नित्यम्, एतस्मात् कारणात् अपि ब्रह्म तु नित्यमेव अस्ति, ब्रह्मणः नित्यत्वमस्ति। महतः अर्थात इदानीम् अग्रिमपदं स्वीकरोति। महतः अर्थात महतत्वात्, यत् महत्तत्त्वमस्ति, महत्तत्त्वम् अस्माभिः पठितं, महत्तत्त्वं तस्मात् महत्तत्त्वम् इति तस्य व्याख्यानं ददाति बुद्ध्याख्यं। बुद्धिरूपं यत् महत्तत्त्वं बुद्ध्याख्यात् परं, परम् इत्युक्ते विलक्षणं, नित्यविज्ञप्ति स्वरूपत्वात् सर्वसाक्षी। एतत् परमात्मतत्त्वं नित्यविज्ञप्ति स्वरूपत्वात् सर्वसाक्षी, अर्थात नित्य विज्ञप्ति स्वरूपः अस्ति परमात्मा। एतदर्थं परमात्मनः ये त्रयः अंशाः उच्यन्ते, सदंशः, चिदंशः, आनन्दांशः, तर्हि चिदंशः एव अस्ति तस्य विज्ञप्ति स्वरूपम्। अतः तदेव नित्य विज्ञप्ति स्वरूपत्वात् परमात्मा नित्य ज्ञान स्वरूपः अस्ति। ज्ञान स्वरूपः इत्युक्ते तस्य स्वरूपम् एव ज्ञानम् अस्ति, ज्ञानम् एव तस्य स्वरूपभूतम् अस्ति, न तु आगमनं भवति, आगतं भवति, आगतं चेत् विस्मृतमपि भवति। अतः तथा नास्ति, स्वरूपतः एव परमात्मा ज्ञान स्वरूपः अस्ति। अतः नित्य विज्ञप्ति स्वरूपत्वात् सर्वसाक्षी, सर्वसाक्षी अर्थात् सर्वोपाधिनां साक्षी अस्ति, तदेव अंतर्भूतः सर्वान्तर्यामी इति। सर्वभूतत्वात्, सर्वभूतात्मत्वात् ब्रह्म, सर्वभूतात्मा इति यदा उच्यते, सर्वभूतात्मा इत्युक्ते तदेव ब्रह्म अस्ति। ब्रह्म इति ब्रह्मि व्यापक इति धातुः भवति, व्यापक व्यापकार्थे एव भवति। ब्रह्म ब्रह्म तदेव इत्युक्ते सर्वव्यापकत्वं, सर्वव्यापकत्वं तदेव ब्रह्म अस्ति, तदेव ब्रह्म सर्वेषाम् अंतःकरणे स्थित्वा सर्वान् यमयति नियमयति। अतः सर्वोपाधिनां साक्षिभूतं सर्वान्तर्यामी तदेव ब्रह्म परमात्मा अस्ति। उक्तं हि एषः परमात्मनः विषये पूर्वं सूचितम्, एष सर्वेषु भूतेषु गूढोत्मान प्रकाशते। पूर्वं द्वितीयमन्त्रपूर्वं पश्यामः चेत् आगच्छति, अर्थात् अयं परमात्मा
सर्वेषु सूक्ष्मत्वेन विद्यमानः सर्वान्तर्यामी रूपेण सर्वेषां साक्षी रूपेण विद्यमानः अयं परमात्मा एतद् ब्रह्म सर्वत्र सर्वरूपेण एतदेव ब्रह्म वर्तते इत्यर्थः। ध्रुवं च, ध्रुवम् इत्युक्ते किं? कूटस्थं नित्यं। कूटस्थम् इत्युक्ते प्रायः यन्त्रागारेषु एकं स्थलं भवति अथवा ग्रामेषु लौहकाराः भवन्ति, ते एकं लौहकीलं स्थापयन्ति, तस्य उपरि एव भिन्न भिन्न लौहानाम् आकारं प्रकारं यच्छन्ति, तदेव अस्ति तेषां कूटः, तस्य नाम एव अस्ति कूटस्थः। अर्थात तस्मिन् कूटे एव छुरिका निर्माणम् अथवा लवित्र निर्माणम् सर्वविध यन्त्राणां निर्माणम् लौहस्य तत्र स्थापयित्वा यत्र ताडनं क्रियते तस्य लौहस्य परिवर्तनं भवति, परन्तु तस्य यत्र स्थापितमस्ति तदपि लौह एव, तस्य परिवर्तनं न भवति, तत् तथैव तिष्ठति। अतः तदेव कूटः, तत् कूटमधिकृत्य कूटस्थम् इति उच्यते। कूटस्थम् इत्युक्ते कूटवत् तिष्ठति इति कूटस्थः। अयं परमात्मा तद्वत् तिष्ठति इत्युक्ते एतस्मिन् परमात्मनि ब्रह्माण्डम् एतत् सर्वमपि जातं चेदपि परमात्मनि किञ्चिदपि परिवर्तनं न भवति। इत्युक्ते मायायाः सर्वेषां गुणानां प्रभावः सर्वेषु उपाधिषु सर्वत्र विद्यते भवति, परन्तु परमात्मनि एकः अपि गुणः, एकस्यपि गुणस्य स्पर्शः न भवति। अतः परमात्मा तु सर्वगुणरहितः एव अस्ति। यथा पृथिव्यादौ सर्वे गुणाः सन्ति, पृथ्वीतः उपरि यथा यथा गच्छामः ते सर्वे गुणाः तेषु सर्वेषु भवन्ति, परन्तु परमात्मनि एकः अपि गुणः न भवति, एकस्यपि गुणस्यपि स्पर्शः नास्ति, तस्मात् तु निर्गुणः, तस्मादेव निर्गुणः इति उच्यते। अतः अयं परमात्मा नित्यं कूटस्थं नित्यं, न पृथिव्यादिवत् आपेक्षिकं नित्यं। यथा पृथ्वी नित्यमस्ति, परन्तु सृष्टि प्रलये पृथ्वी अपि स्वकारणे लयं प्राप्नोति। यद्यपि पृथ्वी नित्या इति उच्यते, तर्कशास्त्रेषु अपि नित्या इति उच्यते, तथापि नित्या च अनित्या च द्विधा व्याख्या क्रियते, तथापि इयं पृथ्वी अपि अनित्य अनित्या एव, एतस्याः अपि लयं भवत्येव, लयं प्राप्यते एव एषा पृथ्वी अपि। एवं न तथा इत्युक्ते तद्वत् ब्रह्म नास्ति, ब्रह्मणः नित्यता पृथिव्यादिवत् नास्ति इत्यर्थः। ब्रह्म तु सदा सर्वदा, अतः उच्यते वेदेषु सदैव ब्रह्म सदैव सौम्येदमग्र आसीत्, अर्थात इयं यत् एतत् सर्वं दृश्यते तदेतत् सौम्य सद्रूपेणेव सदैव तत्पूर्वम् आसीत् इत्युक्ते सदैव आसीत्, तस्मात् एव एतदिति भावः। एवं तदेवं भूतं ब्रह्मात्मानं निचाय्य। इदानीं श्रुतिः किं वदति? एतादृशम् एतद् यदात्मतत्त्वमस्ति एवं प्रकारेण सम्यक् विविच्य विवेचनं कृत्वा एतद् यदात्मतत्त्वमस्ति तस्य निर्णयं कृत्वा अवगम्य ज्ञात्वा बुद्ध्वा तम आत्मानम् अवगम्य तम आत्मानं सम्यक् ज्ञात्वा, सम्यक् ज्ञातं चेत् किं भवति? मृत्युमुखात् प्रमुच्यते इत्युक्ते पुनः तस्य जननं मरणं न भवति। मृत्युमुखात् प्रमुच्यते इत्युक्ते गोचरात्, गोचरात् इत्युक्ते अविद्या काम कर्म
सन्ततिः परिवारः अस्ति अविद्यायाः मायायाः परिवारः कः कामनाः कामनाः सन्ति चेत् कर्माणि कर्माणि सन्ति चेत् पापपुण्यात्मकं फलं धर्माधर्म प्राप्ति चेत् तदनुसारं भोगः विषयप्राप्तिः विषयप्राप्ति भोगः इत्युक्ते सुखदुःखप्राप्तिः पुनः सुखदुःखप्राप्तिः इतोपि सर्वं न समाप्तं चेत् देहः समाप्तः चेत् पुनः अन्यदेहप्राप्तिः अन्यदेहं प्राप्य पुनः कामनाः कर्माणि एतदेव अस्ति अविद्यायाः कार्यं मायायाः कार्यम् अतः अविद्या काम कर्म लक्षणात् विषयात् गोचरात् अर्थात सर्व विषयेभ्यः सह मुक्तः भवति पुनः आवागमनं तस्य न भवति संसारात् सह प्रमुच्यते इत्युक्ते आत्मस्वरूपावस्थितिः तस्य भवति इत्यर्थः। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांति। हरि ओम श्री गुरुभ्यो नमः। हरि ओम। प्रणमामि स्वामी। धन्यवाद स्वामी जी। ओम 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 धन्यवाद स्वामीजी। ओम नारायण। धन्यवाद स्वामी जी। धन्यवादः स्वामीजी। धन्यवादः स्वामी। ओम प्रणमामि स्वामी। प्रणमामि स्वामी। संशयः प्रष्टुम् अनुमतिः अस्ति वा? इदानीं सम्यक् अस्ति वा? भगिनी संशयः प्रष्टुम् इदानीं किमस्ति? मम तु तत्र संशयः किं प्रथमं तु पृथिवी आकाशतः वायुः एवं भवति अन्तः तु पृथिवी भवति। पृथिव्याम् आकाशतः यद्यद् विद्यमानं सर्वगुणानि सन्ति इति शब्दः कथं तत्र स्पर्शरूपरसगन्धः अवगन्तुं शक्यते? शब्दः इति कथम् अवगन्तुं शक्यते तत्र? भूकम्पसमये शब्दः श्रूयते। पृथिव्याः उपरि ताडनं करोति चेत् शब्दः श्रूयते खलु। एवं खननसमये शब्दः श्रूयते। विस्फोटसमये पृथिव्यामपि अन्तः विस्फोटः भवति पृथिव्यापि शब्दः श्रूयते। अस्तु। पर्वतस्य एकः भागः पतति चेत् श्रूयते खलु। अस्तु एवम् अवगतम्। अतः शब्दः अस्ति तत्र। अस्तु। अन्य मम संशयः किम् इत्युक्ते प्रलयकाले जले पृथिव्याः पृथिवी तु जले प्रलयं प्राप्नोति इति तद् कथं जलस्य अधः पृथिवी एव तलमेव भविष्यति किल। तत्र यत्र कुत्रापि भवति चेदेव तदुपरि जलं स्थातुं शक्यते इति विचित्ररूपेण पृच्छामि वा अहं तत्। चिन्ता मास्तु तथैव विचित्ररूपेण अपि चिन्तनं करोतु। इदानीं पृथ्वी आकाशे वर्तते किल। आम् तदपि पृथ्वी आकाशे एव अस्ति खलु। यथा चन्द्रः आकाशे अस्ति मंगलग्रहः आकाशे अस्ति बुधग्रहः आकाशे अस्ति तथैव पृथ्वी अपि आकाशे एव किल। अथवा पृथ्वी कुत्रचित् स्थिता अस्ति आकाशे एव अस्ति। एवं चेत् पृथिव्याम् एव समुद्रः अस्ति खलु। पृथ्वी भ्रमति किल उपरि यदा गच्छति। जलं किमर्थं न पतति तस्य समुद्रस्य। पृथिव्यां विद्यमानः समुद्रः समुद्रे विद्यमानं कियत् जलमस्ति तत् जलं पृथिवीतः अधः किमर्थं न पतति। आमां तदर्थम् एक सैन्टिफिक् एवं वदामः वयं। तदैव ईश्वर तदेव अस्ति मायायाः कार्यमस्ति। मायायाः एवमेव कार्यमस्ति। अतः तदेव माया स्वयं सैन्स् अस्ति सैन्टिस्ट् अस्ति वा किमपि वदतु। इदानीं मायायाः कार्यमस्ति। इदानीं जलं स्वीकृत्य भवती एकद्रोणीं जलं स्वीकरोतु तत्र 1 किलो परिमितं मृद् स्वीकरोतु। जले स्थापयति चेत्
मृद् पुनः 1 किलो परिमितं तथैव तद्वत् तिष्ठति न तिष्ठति किल जले मिश्रितं भवति अतः प्रवहमानं जलमपि जले अपि मृद् अस्ति खलु एतत्तु स्थूलमस्ति सूक्ष्मतया यदा विचारं करोति तदा तत्र तादृशं ततः तस्य कणाः अपि न अतः सैद्धान्तिकतया पृथ्वी यदा लयं प्राप्नोति पृथिव्याः स्वरूपं सर्वं जलरूपं भवति जलं सम्पूर्णम् अग्निरूपं भवति अग्निः सम्पूर्णतः वायुरूपं प्राप्नोति वायुः सम्पूर्णतः आकाशरूपं प्राप्नोति आकाशः पुनः महत्तत्त्वरूपं प्राप्नोति मायारूपं प्राप्नोति इत्येषः क्रमः अस्ति अतः एवं सर्वं स्थूलतया विचारं कुर्मः चेत् स्थूलतया विचारेणपि स्थूलतया अपि उत्तरं प्राप्यते पूर्वतनकाले पुराण चलनचित्रे एवं भवति विराट् पुरुषः सर्वं स्वीकरोति तस्य मुखात् स्वीकरोति एवं भवति सर्वं प्रलयकाले एवं पूर्वं दृष्टं तदपि चिन्तयतु सर्वं दृष्टान्तमस्ति एवमेव भवति इदानीम् अगस्त्यमुनिं भवती श्रुतवती आम् आम् सः सागरं पीतवान् किल आम् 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 मुनिः कुत्र आसीत् मुनिः तत्रैव आसीत् तस्य उदरे तस्य सागरं पीत्वा अपि मुनेः देहवर्धनं न अभवत् किल मुनिः तदेव 6 फीट् अथवा 7 पादपरिमितं 7 फीट् पर्यन्तं यावत् तस्य देहः आसीत् तावदेव देहः आसीत् समग्रं समुद्रं पीत्वा अपि आसीत् खलु एवमेव चिन्तयतु अस्तु अस्तु अगस्त्यमुनिः तु अस्माकं तमिळ्नाडु राज्ये समीपत्य श्री ललिता परमेश्वर्याः मन्दिरमस्ति अत्र तिरुमेचूर् इति तदैव पूर्वतनकाले कृतयुगतः अस्ति इति पठितवती अहं तत्र तदैव श्रीपुरम् ईश्वरीयं कार्यम् एवमेव अस्ति अतः उच्यते सर्वं माया अस्ति भगवान् शङ्कराचार्यः यदा वदति एतद् दृश्यते वस्तुतः किमपि नास्ति एवमेव अस्ति तद् जलं सागरः दृश्यते स्म अगस्त्यमुनिः तथा पीतवान् न दृश्यते तावदेव अस्तु माया एवमेव अस्ति अतः जगत् मिथ्या इति उच्यते खलु ब्रह्म सत्यं जगन्मिथ्या जीवो ब्रह्मैव नापरः तदर्थमेव उच्यते अयं बोधः एवं सहजः नास्ति एवं सहजतया एवं कोऽपि कदाचित् शृणोति परन्तु तस्य बुद्धौ यदा विचारं करोति चेत् न प्रविशति यतोहि तर्कदृष्ट्या परं सत्यम् एतदेव अस्ति अतः स्वप्नदृष्टान्तः उच्यते यथा स्वप्ने सर्वं तत्सर्वं सत्यमेव भवति स्वप्नकाले तथैव जाग्रत्काले अपि सर्वं सत्यमेव अस्ति परन्तु जाग्रत् अपि स्वप्नः एव अस्ति अहं पाठयामि तदपि स्वप्नः एव अस्ति भवन्तः शृण्वन्ति तदपि स्वप्नः एव अस्ति सर्वमेव अस्ति परमेश्वरस्य इयमेव लीला अस्ति परमेश्वरः स्वयं भवतां सर्वेषां स्वरूपेण मम स्वरूपेण सर्वत्र सह एव अस्ति अविद्यायाः कार्येण स्वरूपबोधः नास्ति अतः वयं रोदनं कुर्मः स्वरूपबोधः भवति चेत् एतद् देहं स्वीकृत्यपि रोदनं न भविष्यति देहः अस्ति चेत् अपि रोदनं न भविष्यति तदेव प्रमुखमस्ति आहत्य प्रलयः तु एवमेव भवति परन्तु सृष्टिसमये प्रलयः अपि कतिविधाः सन्ति एकं तु नित्यप्रलयः अस्ति नित्यप्रलयः इत्युक्ते प्रतिदिनं वयं निद्रां कुर्मः किल
तस्मिन् समये अस्माकं देहः सर्वं किमपि किमपि न भवति। नित्यप्रलयः अस्ति। पुनः प्रातः जागरणं कृत्वा पुनः व्यवहारं कुर्मः इति प्रतिदिनं प्रत्येकस्यापि अयं प्रलयः अपि उच्यते, अयं नित्यप्रलयः अस्ति। तथैव ब्रह्मणः एकदिनसमाप्ति अनन्तरं प्रलयः भवति, युगप्रलयः भवति। ब्रह्मणः एकदिनसमाप्ति अनन्तरं यदा प्रलयः भवति युगप्रलयः इत्युक्ते युगाणां कश्चन एकः समूहः ब्रह्मणः एकस्मिन् दिने भवति। अनन्तरं ब्रह्मा यस्मिन् दिने निद्रां गच्छति तस्मिन् दिने सर्वं लयं प्राप्नोति। अनन्तरं ब्रह्मणः दिनस्य कालं यावदासीत् शयनस्य निद्रायाः अपि कालं तावदेव भवति। तावत् कालपर्यन्तं सृष्टिः किमपि नास्ति। अनन्तरं ब्रह्म जागृतः भवति, तदा सृष्टिः भवति। एषा सृष्टिः तादृशी एव अस्ति यथा वयं रात्रौ शयनं कुर्मः, प्रातः जागरणं कुर्मः। प्रातः जागरणं कुर्मः तर्हि अयमेव देहः, एतेन देहेनैव व्यवहारं कुर्मः। तथैव ब्रह्मा यदा जागरणं करोति तर्हि ब्रह्मणः अयमेव देहः। अयमेव देहः इत्युक्ते एषा एव पृथिवी, एषः एव आकाशः, एषः एव अग्निः, अयमेव देहः। एतस्मिन् देहे पुनः पृथिव्याम् उपाधयः न आसन्, इत्युक्ते वृक्षादयः न आसन्, पुनः वृक्षाः उत्पन्नाः भवन्ति, पुनः मनुष्याः प्राणिनः सर्वे उत्पन्नाः भवन्ति, पुनः फुल्फ्लेत् प्राप्नोति, कार्यं करोति। एवं ब्रह्मणः शतवर्षाणाम् आयुः, अतः शतवारं लयः भवति, सोऽपि एकः प्रलयः सृष्टेः। ब्रह्मणः शतवर्षाणां समाप्ति अनन्तरम् एकः प्रलयः अस्ति, सः महाप्रलयः इति उच्यते। पुनः अपरः ब्रह्मा कश्चन देहं प्राप्नोति, अनन्तरं सः पुनः पूर्वब्रह्मा यथा सृष्टिं कृतवान् आसीत् तथैव सः सृष्टिं करोति। अतः अपरः ब्रह्मा यदि भवितुम् इच्छति तर्हि तादृशं तपः करोतु येन एकवारं ब्रह्मा भवितुं शक्नोति। आहत्य एतदेवमेव अस्ति, एवमेव क्रमः। एषा एव मायायाः कार्यं। मायाशक्तिद्वारा ईश्वरः एवमेव सर्वरूपेण भवति। अस्तु। एकपक्षे अवगमनं भवति इति यदा वयं चिन्तयामः, झटिति अवगमनं नास्ति इत्यपि अस्माकं सांसारिककार्यम् अस्ति। इदानीं भवती भारते अस्ति वा अमेरिकायाम् अस्ति? भारते। इदानीं भवती चिन्तयिष्यति कति कार्याणि सन्ति। अल्पाहारः निर्मातव्यः, चायं दातव्यम् अस्ति, कश्चन आगच्छति, कुत्रचित् गन्तव्यं, किमपि कार्यमस्ति, आपणः गन्तव्यः, शाकम् आनेतव्यम्। अतः तत्सर्वम् आगच्छति झटिति, एतत् झटिति विस्मर्यते। यतोहि तेषां प्रभावः अधिकः अस्ति, ते झञ्झावातरूपेण आगच्छन्ति। अतः तेषां झटिति आगमनमस्ति, एतस्य झटिति गमनमस्ति। एवमस्ति। पुनः विचारं करोति चेत् पुनः प्राप्नोति। अवगतम्? धन्यवादः। संस्कारः अस्ति, संस्कारस्य प्रभावः भवति। अस्तु, पुनर्मिलामः सर्वेभ्यः। ओम नारायण। ओम